मनस्ते पादाब्जे निवसतु वचः स्तोत्रफणितौ। मनस्ते पादाब्जे निवसतु वचः स्तोत्रफणितौ। करश्चाभ्यर्चायां श्रुतिरपि कथाकर्णनविधौ। करश्चाभ्यर्चायां श्रुतिरपि कथाकर्णनविधौ। तव ध्याने बुद्धिर्नयनयुगलं मूर्तिविभवे। तव ध्याने बुद्धिर्नयनयुगलं मूर्तिविभवे। परग्रन्थैः किं वा परमशिव जाने परमतः। परग्रन्थैः किं वा परमशिव जाने परमतः। यथा बुद्धिः शुक्तौ रजतमिति काचाश्मनिमणि। यथा बुद्धिः शुक्तौ रजतमिति काचाश्मनिमणि। जले पैष्टे क्षीरं भवति मृगतृष्णासु सलिलं। जले पैष्टे क्षीरं भवति मृगतृष्णासु सलिलं। तथा देवभ्रान्त्या भवति भवदन्यं जडजनो। तथा देवभ्रान्त्या भवति भवदन्यं जडजनो। महादेवेशं त्वां मनसि च नमत्वा पशुपते। महादेवेशं त्वां मनसि च नमत्वा पशुपते। गभीरे कासारे विशति विजने घोरविपिने। गभीरे कासारे विशति विजने घोरविपिने। विशाले शैले च भ्रमति कुसुमार्धं जडमतिः। विशाले शैले च भ्रमति कुसुमार्धं जडमतिः। समर्प्यैकं चेतः सरसिजमुमानाथ भवते। समर्प्यैकं चेतः सरसिजमुमानाथ भवते। सुखेनावस्थातुं जन इह न जानाति किमहो। सुखेनावस्थातुं जन इह न जानाति किमहो। नरत्वं देवत्वं नगवनमृगत्वं मशकता। नरत्वं देवत्वं नगवनमृगत्वं मशकता। पशुत्वं कीटत्वं भवतु विहगत्वादिजननं। पशुत्वं कीटत्वं भवतु विहगत्वादिजननं। सदा त्वत्पादाब्जस्मरणपरमानन्दलहरी। सदा त्वत्पादाब्जस्मरणपरमानन्दलहरी। विहारासक्तं चेत् हृदयमिह किं तेन वपुषा। विहारासक्तं चेत् हृदयमिह किं तेन वपुषा। वटुर्वागेही वा यतिरपि जटी वा तदितरो। वटुर्वागेही वा यतिरपि जटी वा तदितरो। नरो वा यः कश्चिद् भवतु भव किं तेन भवति। नरो वा यः कश्चिद् भवतु भव किं तेन भवति। यदीयं हृत्पद्मं यदि भवदधीनं पशुपते। यदीयं हृत्पद्मं यदि भवदधीनं पशुपते। तदीयस्त्वं शम्भो भवसि भवभारं च वहसि। तदीयस्त्वं शम्भो भवसि भवभारं च वहसि। गुहायां गेहे वा बहिरपि वने वाद्रिशिखरे। गुहायां गेहे वा बहिरपि वने वाद्रिशिखरे। जले वा वह्नौ वा वसतु वसतेः किं वद फलं। जले वा वह्नौ वा वसतु वसतेः किं वद फलं। सदा यस्यैवान्तःकरणमपि शम्भो तव पदे। सदा यस्यैवान्तःकरणमपि शम्भो तव पदे स्थितं चेद्योगोऽसौ स च परमयोगी स च सुखी। स्थितं चेद्योगोऽसौ स च परमयोगी स च सुखी। असारे संसारे निजभजनदूरे जडधिया। असारे संसारे निजभजनदूरे जडधिया। भ्रमन्तं मामन्धं परमकृपया पातुमुचितं। भ्रमन्तं मामन्धं परमकृपया पातुमुचितं। मदन्यः को दीनस्तव कृपणरक्षाति निपुणः। मदन्यः को दीनस्तव कृपणरक्षाति निपुणः। त्वदन्यः को वा मे त्रिजगति शरण्यः पशुपते। त्वदन्यः को वा मे त्रिजगति शरण्यः पशुपते। प्रभुस्त्वं दीनानां खलु परमबन्धुः पशुपते। प्रभुस्त्वं दीनानां खलु परमबन्धुः पशुपते। प्रमुख्योऽहं तेषामपि कुमुत बन्धुत्वमनयोः। प्रमुख्योऽहं तेषामपि किमुत बन्धुत्वमनयोः। त्वयैव क्षन्तव्या शिव मदपराधाश्च सकलाः। त्वयैव क्षन्तव्या शिव मदपराधाश्च सकलाः। प्रयत्नात् कर्तव्यं मदवनमियं बन्धुसरणिः। प्रयत्नात् कर्तव्यं मदवनमियं बन्धुसरणिः। उपेक्षा नो चेत् किं न हरसि भवद्ध्यानविमुखाम्। उपेक्षा नो चेत् किं न हरसि भवद्ध्यानविमुखाम्। दुरासा भूयिष्ठां विधिलिपिमशक्तो यदि भवान्। दुराशा भूयिष्ठां विधिलिपिमशक्तो यदि भवान्। शिरस्तद्वैधात्रं न खलु सुवृत्तं पशुपते। शिरस्तद्वैधात्रं न खलु सुवृत्तं पशुपते। कथं वा निर्यत्नं करनखमुखे नैव लुलितं। कथं वा निर्यत्नं करनखमुखे नैव लुलितं। विरिञ्चिद्दीर्घायुर्भवतु भवता तत्परशिरः। विरिञ्चिद्दीर्घायुर्भवतु भवता तत्परशिरः। चतुष्कं संरक्ष्यं स खलु भुवि दैन्यं लिखितवान्। चतुष्कं संरक्ष्यं स खलु भुवि दैन्यं लिखितवान्। विचारः को वासौ विशदकृपया पाति शिवते। विचारः को वासौ विशदकृपया पाति शिवते। कटाक्षव्यापारः स्वयमपि च दीनावनपरः। कटाक्षव्यापारः स्वयमपि च दीनावनपरः। फलाद्वा पुण्यानां मयि करुणया वा त्वयि विभो। फलाद्वा पुण्यानां मयि करुणया वा त्वयि विभो। प्रसन्नेऽपि स्वामिन् भवदमलपादाब्जयुगलं। प्रसन्नेऽपि स्वामिन् भवदमलपादाब्जयुगलं। कथं पश्येयं मां स्थगयति नमः सम्भ्रमजुषां। कथं पश्येयं मां स्थगयति नमः सम्भ्रमजुषां। निलिम्पानां श्रेणिर्निजकनकमाणिक्यमकुटैः। निलिम्पानां श्रेणिर्निजकनकमाणिक्यमकुटैः। त्वमेको लोकानां परमफलदो दिव्यपदवीं। त्वमेको लोकानां परमफलदो दिव्यपदवीं। वहन्त्यस्त्यन्मूलां पुनरपि भजन्ते हरिमुखाः। वहन्तस्त्वन्मूलां पुनरपि भजन्ते हरिमुखाः। वहन्तस्त्वन्मूलां पुनरपि भजन्ते हरिमुखाः। कियद्वा दाक्षिण्यं तव शिवमदासा च कियती। कियद्वा दाक्षिण्यं तव शिवमदासा च कियती। कदा वा मद्रक्षां वहसि करुणापूरितदृशा। कदा वा मद्रक्षां वहसि करुणापूरितदृशा। दुरासा भूयिष्ठे दुरधिप गृहद्वारघटके। दुरासा भूयिष्ठे दुरधिप गृहद्वारघटके। दुरन्ते संसारे दुरितनिलये दुःखजनके। दुरन्ते संसारे दुरितनिलये दुःखजनके। मदायासं किं न व्यपनयसि कस्योपकृतये। मदायासं किं न व्यपनयसि कस्योपकृतये। वदेयं प्रीतिश्चेत्तव खलु कृतार्था वयमपि। वदेयं प्रीतिश्चेत्तव खलु कृतार्था वयमपि। सदा मोहाटव्यां चरति युवतीनां कुचगिरौ। सदा मोहाटव्यां चरति युवतीनां कुचगिरौ। नटत्याशा शाखा स्वटति झटिति स्वैरमभितः। नटत्याशा शाखा स्वटति झटिति स्वैरमभितः। कपालिन् भिक्षो मे हृदयकपिमत्यन्तचपलम्। कपालिन् भिक्षो मे हृदयकपिमत्यन्तचपलम्। दृढं भक्त्या बद्ध्वा शिव भवदधीनं कुरु विभो। दृढं भक्त्या बद्ध्वा शिव भवदधीनं कुरु विभो। धृतिस्तम्भाधारं दृढगुणनिबद्धां सगमनां। धृतिस्तम्भाधारां दृढगुणनिबद्धां सगमनां। विचित्रां पद्माढ्यां प्रतिदिवससन्मार्गघटितां। विचित्रां पद्माभ्यां प्रतिदिवससन्मार्गघटितां। स्मरारे मच्चेतस्फुटपटकुटीं प्राप्य विसदां। स्मरारे मच्चेतस्फुटपटकुटीं प्राप्य विसदां। जय स्वामिन् शक्त्या सह शिवगणैः सेवित विभो। जय स्वामिन् शक्त्या सह शिवगणैः सेवित विभो। प्रलोभाद्यैरर्धाहरणपरतन्त्रोधनिगृहे। प्रलोभाद्यैरर्धाहरणपरतन्त्रोधनिगृहे। प्रवेशोद्युक्तः सन् भ्रमति बहुधा तस्करपते। प्रवेशोद्युक्तः सन् भ्रमति बहुधा तस्करपते। इमं चेतश्चोरं कथमिह सहे शङ्कर विभो। इमं चेतश्चोरं कथमिह सहे शङ्कर विभो। तवाधीनं कृत्वा मयि निरपराधे कुरु कृपां। तवाधीनं कृत्वा मयि निरपराधे कुरु कृपां। करोमि त्वत्पूजां सपदि सुखदो मे शिव विभो। करोमि त्वत्पूजां सपदि सुखदो मे शिव विभो। विधित्वं विष्णुत्वं दिशसि खलु तस्याः फलमिति। विधित्वं विष्णुत्वं दिशसि खलु तस्याः फलमिति। पुनश्च त्वां द्रष्टुं दिवि भुवि वहन् पक्षिमृगता। पुनश्च त्वां द्रष्टुं दिवि भुवि वहन् पक्षिमृगताम् अदृष्ट्वा तत्खेदं कथमिह सहे शङ्कर विभो। अदृष्ट्वा तत्खेदं कथमिह सहे शङ्कर विभो। कदा वा कैलासे कनकमणिसौधे सह गणैः। कदा वा कैलासे कनकमणिसौधे सह गणैः। वसन् शम्भोरग्रे स्फुटघटितमूर्धाञ्जलिपुटः। वसन् शम्भोरग्रे स्फुटघटितमूर्धाञ्जलिपुटः। विभो साम्ब स्वामिन् परमशिव पाहीति निगदन्। विभो साम्ब स्वामिन् परमशिव पाहीति निगदन्। विधातॄणां कल्पान् क्षणमिव विनेष्यामि सुखतः। विधातॄणां कल्पान् क्षणमिव विनेष्यामि सुखतः।